श्री दुर्गासप्तशति पदव अध्यायम् श्री ये नमः उत्तरचरित्रः शुम्भवध ध्यानम् ॐ उत्तप्त हेमरुचिरां रविचन्द्रवह्नि नेत्रान् धनुश्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च धधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम् ऋषिरुवाच निशुम्भन्निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलञ्च शैवाशुंभ क्रुद्धो ब्रवीद्वच बलावले पादुष्टे त्वं मा दुर्गे बलमाश्रित्य युध्यसे याति मानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका देव्युवाच अहं विभूत्या बहुभिरिह रूपैर्यदास्थिता तत्संहृतं मयैकैव तिष्ठां स्थिरो भव ऋषिर्वाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शस्त्रैः तथा स्त्रेष्ठचैव दारुनै हि तायोर युद्धमाभूतभूय सर्वलोकाभयंकरम् शतशो मुमुचेयान्यथाम्बिका वा भंजतानि दैत्येन्द्रस तत्प्रतिघातक अत्रुभिहि मुक्तानि ते न्यास्त्रानि दिव्यानि परमेश्वरी बभञ्जलीलयैवो ग्रहङ्कारोच्चारणादिभिः तत शरशतैद्देविमाच्छादयतसोऽसुरः सापि तत्कुपिता देवि धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यधावत्तदा देवीन् दैत्या नामधिपेश्वरः तस्यापत एवाशु खड्गञ्चिच्छेदचण्डिका धनुर्मुक्तैः श्रितैर्बाणैश्चर्मचार्ककरामलम् हताश्व दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरङ्घोरमम्बिकानि धनोद्यतः चिच्छेदापततस्तस्य मुद्गरन्निशितैश्वरैः तथापि सोभ्य धावत्ताम मुष्टिमुध्यम्य वेगवान समुष्टिं पातयामा स हृदये दैत्य पुंगवः देव्यास्तञ्चापि सा देवी तले नूरस्य ताडयत तलप्रहाराभिहतो निपपातमही तले स दैत्यराजस सहसा पुनरेव ततोद्धितः उत्पत्य च प्रगृह्योच्चैर्देवी गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनां विकासः भ्रामयामास तले सक्षिप्तो धरणीं प्राप्य मुष्टि मुद्यम्य वेगिता अभ्यधावत दुष्टात्मा चंडिका निधने तमायान्तन्ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्वा शूलेन वक्षसि सगतासुः देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवापनिर्मल उत्पातमेघाः सोल्काये प्रागा संस्थे समययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः मानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितम् जगुः अवादयम् अवादयस्तथैवान्येन नृतुश्चाप्सरोगणाः ववुः पुण्यास्तथा वाताः सुप्रभो भू जज्वलुश्चाग्नयः शान्ता, शान्ता दिग्जनितस्वनाः ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये शुम्भमोक्षो नाम दशमः